శ్రీ సుబ్రహ్మణ్య భుజంగ ప్రయాత స్తోత్రం. గణేశం నమస్కృత్య గౌరీకుమారం గజాస్యం గుహస్యాగ్రజాతం గభీరం ప్రళంబోదరం శూర్పకర్ణం త్రినేత్రం ప్రవచ్చే భుజంగ ప్రయాతం గుహస్య పృతచ్చట్టికిరీట స్ఫురద్దివ్యరత్న ప్రభాక్షిప్త మార్తాండ కోటి ప్రకాశం చలత్కుండలోజ్జత్సకుండస్థలాంతం మహానర్గహారోజ్వలత్ కంబుటంకం శరత్పూర్ణచంద్ర ప్రభాచారువక్త్రం విరాజల్లలాటం కృపాపూర్ణనేత్రం లసద్భూసునాసాపుటం విద్రుమోష్టం సుదంతావలిం సుస్మితం ప్రేమపూర్ణం ద్విషద్బాహుదండాగ్రదేదీప్యమానం క్వనత్ కంకణాలంకృతోదారహస్తం లసన్ముద్రికారాత్ర రాజత్కరాగ్రం క్వణాత్కిరీటకమ్య కాంచీకలాపం విశాలోదరం విస్ఫురత్పూర్ణకుక్షిం కటో స్వర్ణసూత్రం తటిద్వర్ణగాత్రం సులావణ్యనాభీర్సరస్థిరరాజా స్తుశైవాలరోమావలీరోచమానం సుకల్లోలवीचीवलीरोचमानं लसन्मध्यसुंसृक्तवासोवसानं स्फुरच्चारुदिव्योरुजङ्गासु गुल्फं विकस्वत्पदाब्जं नकेन्दुप्रभाढ्यं द्विषट्पङ्कजाक्षं महाशक्तियुक्तं त्रिलोकप्रशस्तं सुषिक्ते पुरस्तं प्रपन्नार्तिनाशं प्रसन्नं फणीशं परब्रह्मरूपं प्रकाशं परेशं कुमारं वरेण्यं शरण्यं सुपन्यं सुलावण्यपुण्यं सुरेशानुवर्ण्यं लसत्पूर्णकारुण्यलक्ष्मी शरण्यं सुकारुण्यमार्याग्रगण्यं नमामि स्फुरद्दत्र पीठोपरि भाज्रमानं यदम्बोजमध्ये महासन्निधानं समावृत्तजानुप्रभोशोभमानं सुरैः सेव्यमानं भजे बर्हियानं ज्वलच्चारुचामीकरादर्शपूर्णं चलच्चामरच्छत्रध्वजाढ्यं सुवर्णामलान्दोलिकामध्यसंस्थं महाहीन्द्ररूपं भजे सुप्रभातं धनुर्बाणचक्राभयं वज्रकेटं त्रिशूलासि पाशाङ्कुशाभीतिशङ्कं ज्वलत्कङ्कुटं प्रोल्लसद्धा दशाक्षं प्रशस्तायुधं षण्मुखं तं भजेऽहं स्वरच्चारुगण्डद्विषत् बाहुदण्डं श्रितामर्त्यषण्डं सुसम्पत्करण्डं द्विषद्दंशखण्डं सदा दानशौण्डं भवप्रेमपिण्डं भजे सुप्रचण्डं सदा दीनपक्षं सुरद्विपक्षं संहृष्टानभक्ष्यप्रदानैकदक्षं श्रितामर्त्यवृक्षं महादैत्यशिक्षं बहुक्षीणपक्षं भजे द्वादशाक्षं त्रिमूर्तिस्वरूपं त्रयीसत्कलापं त्रिलोकादिनाथं त्रिनेत्रात्मजातं विशक्त्या प्रयुक्तं सुपर्ण्यप्रशस्तं त्रिकालज्ञमिष्टार्थदं तं भजेऽहं विराजद्भुजङ्गं विशालोत्तमाङ्गं विशुद्धात्मसङ्गं विवृद्धप्रसङ्गं विचिन्त्यं शुभाङ्गं विकृत्ता सुराङ्गं भवद्यादिभङ्गं भजे कङ्कुलिङ्गं गुहस्कन्दगाङ्गेय गौरीसुतेश प्रियकौञ्चिभित्तारकारे सुरेश मयूरासनाशेष दोषप्रणाश प्रसीद प्रसीद प्रभो चित्प्रकाश लपन् देवसेनेश भूतेश शेष स्वरूपाग्रिभ्युः कार्तिकेयान्नदातः यदेत्तं स्मरिष्यामि भक्त्या भवन्तं तदा मे षडास्य प्रसीद प्रसीद भुजे शौर्यधैर्यं करे दानधर्मः काटाक्षेति शान्तिः षडास्येषु हास्यं यदाब्जे दया यस्य तं देवमान्यं कुमारान् जानेन जानेन जाने मही निर्जरेशान् महानृत्य तोषात् विहङ्गादिरूढाद् विलान्तार् विगूढात् महेशात्मजातान् महाभोगिनाथा महादैवमन्यत्र मन्येन मन्ये स्तुरोतुङ्गशृङ्गारसङ्गीतपूर्ण प्रसङ्गप्रिया सङ्गसम्मोहनाङ्ग भुजङ्गेश भूतेश भृङ्गेश तुभ्यं नमः कङ्कुलिङ्गाय तस्मै नमस्ते नमः कालकण्ठप्ररूढाय तस्मै नमो नीलकण्ठादिरूढाय तस्मै नमः प्रोल्लसच्चारुचूडाय तस्मै नमो दिव्यरूपाय शान्ताय तस्मै नमस्ते नमः पार्वतीनन्दनाय स्फुरच्चित्रबर्हिकृतस्यन्दनाय
नमश्चर्तिताङ्गोज्ज्वल चन्दनाय प्रविच्छेदितप्राणभृदन्तनाय नमस्ते नमस्ते जगत्पावनाय स्वरूपाय तस्मै जगज्जीवनाय नमस्ते नमस्ते जगद्विन्दिताय हारूपाय तस्मै जगन्मोहनाय नमस्ते नमस्ते नमः क्रौञ्चभेत्रे नमस्ते नमस्ते नमो विश्वकर्त्रे नमस्ते नमस्ते नमो विश्वगोप्त्रे नमस्ते नमस्ते नमो विश्वहन्त्रे नमस्ते नमस्ते नमो विश्वभर्ते नमस्ते नमस्ते नमो विश्वदात्रे नमस्ते नमस्ते नमो विश्वनेत्रे नमस्ते नमस्ते नमो विश्वशास्त्रे नमस्ते नमः शेषरूपाय तुभ्यं नमस्ते नमो दिव्यचापाय तुभ्यं नमस्ते नमः सत्प्रतापाय तुभ्यं नमस्ते नमः सत्कलापाय तुभ्यं नमस्ते नमः सत्किरीटाय तुभ्यं नमस्ते नमः स्वर्णपीठाय तुभ्यं नमस्ते नमः सल्ललाटाय तुभ्यं नमस्ते नमो दिव्यरूपाय तुभ्यं नमस्ते नमो लोकरक्षाय तुभ्यं नमस्ते नमो दीनरक्षाय तुभ्यं नमस्ते नमो दैत्यशिक्षाय तुभ्यं नमस्ते नमो द्वादशाक्षाय तुभ्यं भुजङ्गाकृते त्वत्प्रियार्थमयेदं भुजङ्गप्रयातेन वृत्तेन क्लप्तं तव स्तोत्रमेतत्पवित्रं सुपन्यं परानन्दसन्दोहसंवर्धनाय त्वदन्यत्परं दैवतं नाभिजाने प्रभो पाहि सम्पूर्णदृष्टानुगृह्य यथाशक्तिभक्त्या कृतं स्तोत्रमेकं विभो मे परादं क्षमस्वाखिलेश इदं तारकारे गुणस्तोत्रराजं पठन्तस्त्रिकालं प्रपन्ना जनाये सुपुत्राष्टभोगानि हत्वेव भुक्त्वा लभन्ते तदन्ते परं स्वर्गभोगम् इति श्रीसुब्रह्मण्यभुजङ्गप्रयातस्तोत्रम्।